جاديوني مهاتما دها نام نام ام كيسا مدهسيان بكشام امياك ديوني نها وردسيا ورينيسيا بسفروبسيا ديما دها نام نام ام كيسا مدهسيان Visvarupasya dhimataha Srunu namnam jayam krishna Yaduttam padmayonina Dasanama sahasrami Yanyaka prapitamaha Tani nirmadhyamanasa Dadhugrutam ibodhrutam Girisaram yadha पसारम यधामधु ध्रुतासारम यधामंदह तदैतस्सारम अद्भुतम सर्वपापापहमिदं चतुर्वेद समन्वितम् प्रयत्नेनाधिगन्तव्यम् धार्यं च प्रयतात्मना पौष्टिकं चैव रक्षोघ्नं पावनं महत् इदं भक्त्याय दातव्यं श्रद्धया नास्तिकाय च नाश्रद्धदानरूपाय नास्तिकाय जितात्मने यश्चाभ्यसूयते देवं कारणात्मानमीश्वरं सकृष्णनरकं याति सह पूर्वै सहात्मजैः इदं ध्यानमिदं योगमिदं ध्येयमनुत्तमम् इदं जप्यमिदं ज्ञानं रहस्यमिदमुत्तमम् यम् ज्ञात्वात्यन्तकाले विगच्छेत परमां गतिम् पवित्रं मङ्गलं मेध्यं कल्याणमिदमुत्तमम् इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामहः सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत् तदा प्रभृति चैवायां ईश्वरस्य महात्मनः स्तवरादयति ख्यातो जगत्यमरपूजितः ब्रह्मलोकादयं स्वर्गे स्तवराजोऽवतारितः यतस्तण्डिः पुरा प्राप्य तेन तण्डीकृतो भवेत् स्वर्गाच्चैवात्र भूलोकम् तण्डिनाह्यवतारितः सर्वमङ्गलमाङ्गल्यम् सर्वपाप प्रणाशनम् निगदिष्ये महाबाहो स्तवानामुत्तमं स्तवम् ब्रह्मणामपि यद्ब्रह्म पराणामपि यत्परम् तेजसामपि यत्तेज तपसामपि यत्तपः शान्तानामपि यत्शान्तो द्युतीनामपि याद्युतिः दान्तानामपि यो दान्तो धीमतामपि या च धीः देवानामपि यो देवा ऋषीणा
प्रभा प्रभवतामपि योगिनामपि योगी कारणानां च कारणं यतो लोकः संभवन्ति संभवन्ति यतः पुनः सर्वभूतहरः प्रभुः प्रवृत्तिश्च निवृत्तिश्च नियतश्चाश्वतो ध्रुवः स्मशानवासी भगवन् अचरो गोचरो गणः अभिवाद्यो महाकर्मा तपस्वी भूतभावनः उन्मत्तवेषः प्रच्छन्नः सर्वलोकप्रजापतिः महारूपो महाकायो वृषरूपो महायशः महात्मा सर्वभूतात्मा प्रसादो नीललोहितः पवित्रं च महांश्चैव नियमो नियमाश्रितः सर्वकर्मा स्वयं भूतो आदिरादिकरो निधिः सहस्राक्षो विशालाक्ष केतुर्ग्रहो बृहपतिर्वरः चन्द्रसूर्यस्य निहित्येतुर्ग्रहो बृहपतिर्वरः आदिरन्तो लयः कर्ता मृगबाणार्पणो नघः महातपा घोरतपा अधीनो दीनसाधकः संवत्सरकरो मन्त्रः प्रमाणं परमं तपः योगी योग्यो महाबीजो महारेता महाबलः सुवर्णरेता सर्वज्ञा सुबीजो बीजवाहनः
पुष्पनिमिषो नीलकण्ठ उमापतिः विश्वरूप स्वयं श्रेष्ठो बलवीरो बलोगणः गणकर्ता गणपति दिग्वासाः कामयेव च मन्त्रविः परमो मन्त्रः सर्वभावकरो हरः कमण्डलुधरो धम्मी बाणहस्तः कपालवान् असने सदग्ने खड्गे पट्टशीजायु धीमः स्रुवहस्तः स्वरूपस्य तेजस्तेजस्करो निधिः मुष्णेषि च सुभद्रस्य बुधग्रो विनतः सदा दीर्घश्च हरिकेतश्च सुदीर्घः कृष्ण एव च शृगालरूपसिद्धार्थो मुण्डः सर्वशुभङ्करः अजस्य बहुरूपश्च गङ्गाधारी कपर्ध्यपि त्रिजटी क्षीरवासाश्च रुद्रस्येनापतिर्विभुः महस्यरो नक्तम् चरस्तिग्ममन्युः सुवक्षतः गजः दैत्यः कालो लोकधाता गुणाकरः सिंहचार्दूलरूपश्च व्याघ्रचन्नाम्बरावृतः कालयोगी महानादः सर्वकामस्य दुष्पदः निशाचरः प्रेतचारी भूतचारी महेश्वरः बहुभूतो बहुधरः स्वर्गानुरमितो गतिः नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः घोरो महातपः पानो नित्यो नीहो निरालयः सहस्रहस्तो विजयो व्यवसायो यतन्द्रितः अधर्षणो दर्शनात्मा यज्ञः कामनाशकः दक्षयागापहारी च सुसहो मध्यमस्तदा तेजोपहारी बलः मुदितोऽर्धो जितो वरः गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः न्यग्रोधरूपो न्यग्रोधः वृक्षकर्मस्थितिर्विभुः सुतीक्ष्णगगनश्चैव महाकायो महासनः विश्वक्सेनो हरिर्यज्ञः संयुगपीडवाहनः तीक्ष्णतापश्च हर्यस्वः सहायः कर्मकालमिते विष्णुप्रसादितो यज्ञः समुद्रो बडबामुखः हुताशनसहायश्च प्रशान्तात्मा हुताशनः उग्रतेजा महातेजा जन्यो विजयत्वादविते ज्योतिषामयनम् सिद्धिः सर्वविग्रह एव च शिखी मुण्डी जटी ज्वाली मूर्तिजो मूर्तगो बली वैणवी पणनीताणि खल
رحمته غنى بلد لا يغمر برجابت مثل باه الوفاد السبت مخها بموجن السسرن هرانيا كبكوت بابها سربتوجه فريغراها بيالا روبا بوهاماتي غراهامالي ترانجا بيتي تريدا سها قارا دروكتا المال سربا بانها بموجنها بانها نسيا سنين رانا يوتي جسر بناتنها سانكا برسادو Sarvasadu Nishevitaha Prastandano Vibhagadnyo Atulyo Yajna Bhagavite Sarvavato Sarvachani Durvata Vasavo Maraha Haimo Hemakaro Yajna Sarvathari Dharottamaha لوهيداكشو مهاكشسيا ويجاياكشو ويساردقا سمغرها نغرها كرتا ستفجير نباسنها مكيو مكيسيا ديهسيا تاهل السربقا مدها سربقان برسادسيا Subalo Balaru Padrike Sarvakama Pradastiva Sarvadas Sarvato Mukaha Akata Nirvirupascha Nipato Hyavate Hagaha Raudra Rupon Suradityo Bahurasmi Subachasi Vasuvego Mahabego, Manovego, Nityacharaha, Sarvavati, Sriyavati, Upadesakaro, Taraha, Muniratma, Niraloka, Sambhagnascha, Sahasradaha, Pakshita, Paksharupascha, Adidipto, بشامبتي ونمضى مدانا هاكامو اسفند تدانونا تها ومدي مسكا ومسكا برادكشنسكا ومناها سيدى يوغي مهاشيسكا سيدى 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 بكشوسك بكشو روبسك ببنوم رضو رميا محاسينو بساكسك سشتي بابو غوام بطيه بجرهستسك بشتم بي شموستم بنجيبك بردتا Vajaspatyo Vajatano Nityamasrita Pujita Brahmachari Lokachari Sarvachari Vicharaviti Ishana Isparaha Kalo Nishachari Pinaka Bhriti Nimittastho nimittam cha Nandin nandikaro harihi Nandishvarasya nandicha Namdano nandivardhanaha Bhagahari nihamta cha Kala brahmapita maha Chatur
ستبتي ستيرها دوالا تسرى تنسجا
सद्यो यज्ञो यज्ञसमाहितः नक्तं कलिश्च कालश्च मकरः कालपूजितः सगणो गणकारश्च भूतवाहनसारथिः भस्मादयो भस्मगोप्त भस्मभूतस्तरुर्गणः लोकपालस्तथा लोको महात्मा सर्वपूजितः शुक्लस्त्रिशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः आश्रमस्थः क्रियावस्थो विश्वकर्ममतिर्वरः विशालशाखस्ताम्रोष्टो अम्बुजालः सुनिश्चलः कपिलः कपिशशुक्लः आयुश्चैव परोपरः विशालशाखस्ताम्रोष्ठो अम्बुजालः सुनिश्चलः कपिलः कपिशशुक्लः आयुश्चैव परो परः गन्धर्वो यदि साक्षात् सुविज्ञेयः सुशारदः परस्वधायुधो देवो अनुकारी सुबान्धवः तुम्बवीणो महाक्रोध ऊर्ध्वरेता जलेशयः उग्रो वंशकरो वंशो वंशनादो ह्यनिन्दितः सर्वाङ्गरूपो मायावी सुहृदो ह्यनिलो नः बन्धनो बन्धकर्ता च सुबन्धनविमोचनः स यज्ञकारिस्तकामारीः महादंष्ट्रो महायुधः बहुधा निन्दितः सर्वः शङ्करः शङ्करोदनः अमरेश महादेवो विश्वदेवः सुरारिः अहिर्भुज्यो निराभश्च चेकितानो कविस्तथा अजैकपाक्षतापाणी त्रिशङ्कुरजितः शिवः धन्वन्तरिर्धूमकेतुः कन्दो वैश्रवणास्तदा धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोधरः प्रभावः सर्वगो वायुः यमा सविता रविः उषम्भुश्च विधाता च माम् धाता भूतभावनः विभुर्वन्न विभावी च सर्वकाम गुणावहः पद्मनाभो महागर्भः चन्द्रवक्त्रानिलो नरः बलवांश्चोपशान्तश्च पुराणः पुण्यज्ञं च कुरुकर्ता कुरुवासी कुरुभूतो गुणौषधः सर्वादयो दर्भचारी सर्वेषाम् प्राणिनाम् पतिः देवदेव सुधासक्तः सदसत् सर्वरत्नविदे कैलासगिरिवासी च हिमवद्गिरि संश्रयः कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः वणिजो वर्धकी वृक्षो वपुलश्चन्दनच्छदः सारग्रीवो महाजक्रुरलोलश्च महौषधः सिद्धार्थकारी सिद्धार्थः छन्दो व्याकरणोत्तरः
सिंहनादः सिंहदष्ट्रः सिंहदः सिंहवाहनः प्रभावात्मा जलत्कालः कालो लोकहितस्तरुः सारङ्गो नवचक्राङ्गः केतुमाली च भावनः भूतालयो भूतपति अहोरात्रमनन्दितः वाहिता सर्वभूतानाम् निलयश्च विभुर्भवः अमोघः संयतोऽप्यस्वो भोजनः प्राणधारणः धृतिमान् मतिमान् दक्षः शत्रुतश्च युगाधिपः गोपाली गोपतिर्ग्रामो गोचर्मवसनो हरिः हिरण्यबाहुश्च तथा गुहापालः प्रवेशकः प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः गान्धारश्च सुवासश्च तपस्तत्त्वोरतिर्नरः महागीतो महानृत्यो अप्सरोगणसेवितः महाकेतुर्महाधातुर्नैकसानुचरश्चरः आवेदनीय आदेशः सर्वगन्धसुखावहः तोरणस्तारणो वादः परधीपतिखेचरः संयोगो वर्धनो वृद्धो अतिवृद्धो गुणाधिकः नित्यात्मा सहायश्च देवासुरपतिः पतिः युक्तश्च युक्तबाहुश्च देवो दिविषु पर्वणा आषाढश्च सुषाढश्च द्रुवोधहरिणो हरः वपुरा वर्तमानेभ्यो वसुश्रेष्ठो महापथः शिरोहारी विमर्शश्च सर्वलक्षणदक्षितः अक्षश्च हृदयोगी च सर्वयोगी महाबलः समाम्नाय समाम्नायः तीर्थदेवो महारथः निर्जीवो जीवनो मन्त्रः सुभाक्षो बहुकर्कशः रत्नप्रभूतो रक्ताङ्गो महान्नवनिपानविते मूलम् विशालोऽह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः आरोहणोऽधिरोहश्च शीलधारी महायशः सेनाकल्पो महाकल्पो योगो योगकरो हरिः युगरूपो महारूपो महानागः नो वधः न्यायनिर्वपणः पादः पण्डितो ह्यचलोपमः बहुमालो महामालः शशीहरिसुलोचनः विस्तारो लवणः कूपस्त्रियुगः सफलोदयः त्रिनेत्रश्च विषण्णाङ्गो मणिविद्धो जटाधरः बिन्दुर्विसर्गः सुमुखः शरः सर्वायुध सहः निवेदनः सुखाजातः सुगन्धारो महाधनुः गन्धपाणी च भगवान् उत्थानः सर्वकर्मणा
सकलसर्व लोचनः तलस्तालः करस्थाली ऊर्ध्वसंहरणो महा क्षत्रं सुक्षत्रो विख्यातो लोकः सर्वाश्रयः क्रमः मुण्डो विरूपो विकृतो दण्डी कुण्डी विकुर्वणः हर्यक्षः कपुभो वज्री शतजिह्वसहस्रपात् सहस्रबुद्धः देवेन्द्रः सर्वदेवमयो गुरुः सहस्रबाहुः सर्वाङ्गः शरण्यः सर्वलोककृत् पवित्रम् त्रिककुन्मन्त्रः कनिष्ठः कृष्णपिङ्गळः ब्रह्मदण्डविनिर्मात्मा शतघ्नि पाशशक्तिमान् पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः गभस्तिर्ब्रह्मकृद्ब्रह्मा ब्रह्मविद्ब्रह्मणो गतिः अनन्तरूपदैकात्मा तिग्मतेज स्वयम्भुवः ऊर्ध्वगात्मा पशुपतिः अन्तरात्मा मनोजवः चन्दनी पद्मनालाग्रः सुरभ्युत्तरणो नरः कर्णिकारमहास्रग्वी नीलमौळिः पिनाकभृते उमापति उमाकान्तो जाह्नवी धृदुमाधवः वरो वराहो वरदो वरेण्यः सुमहाश्वनः महाप्रसादो दमनः जत्रुहा श्वेतपिङ्गळः प्रीतात्मा परमात्मा च प्रयतात्मा प्रधानधृते सर्वपार्श्वमुखस्त्यक्षो धर्मसाधारणो वरः चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः साध्यश्रीः वसुरादित्यो दिवस्वान् सवितामृतः व्यासः सर्गस्तु सङ्क्षेपो विस्तरः पर्ययो नरः ऋतुस्तम्भस्तरो मासः पक्षसङ्ख्यासमापनः कलाकाष्ठालवामात्रा मुहूर्ताः क्षपाः क्षणाः विश्वक्षेत्रम् प्रजाबीजम् लिङ्गमाद्यः सुदीर्घमः सदसद्व्यक्तमव्यक्तम् पिता माता पितामहः स्वर्गद्वारम् प्रजाद्वारम् मोक्षद्वारम् त्रिविष्टपम् निर्वाणम् आह्लादनम् चैव ब्रह्मलोकः परा गतिः देवासुरविनिर्माता देवासुरपरायणः देवासुरगुरुर्देवो देवासुरनमस्कृतः देवासुरमहामात्रो देवासुरगणाश्रयः देवासुरगणाध्यक्षो देवासुरगणाग्रणीः देवादिदेवो देवर्षिः देवासुरवरप्रदः देवासुरेश्वरो विश्वो देवासुरमहेश्वरः स
सर्वदेवमयोचिं च देवतात्मात्मसंभवः उद्भित्रिविक्रमो वैद्यो विरजो नीरजो मरः वीर्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः विबुधोग्रवरसूक्ष्मः सर्वदेवस्तपोमयः सुयुक्तः शोभनो वज्री प्रासानां प्रभवो व्ययः गुहः कान्तो निजः सर्गः पवित्रम् सर्वपावनः शृङ्गी शृङ्गप्रियो बभ्रुराजराजो निरामयः अभिरामः सुरगणो विरामः सर्वसाधनः ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः स्थावराणाम् पतिश्चैव नियमेन्द्रियवर्धनः सिद्धार्थसिद्धभूतार्थो किं त्यस्तत्यव्रतः शुचिः व्रताधिपः परम् ब्रह्मा भक्तानुग्रहकारकः विमुक्तो मुक्ततेजस्य श्रीमान् श्रीवर्धनो जगत् इति उत्तरपीठिका यथा प्रधानम् भगवान् इति भक्त्या स्तुतो मया यम् न ब्रह्मादयो देव विदुस्तत्त्वेन नर्षयः स्तोतव्यमख्यम् वन्द्यम् च तत्प्रोष्यति जगत्पतितम् भक्त्या स्वेवम् पुरस्कृत्य मयो यज्ञपतिर्विभुः ततोऽभ्यनुज्ञा सम्प्राप्य स्तुतो मतिमताम्बरः शिवमेभिः स्तुवन् देवम् नामभिः पुष्टिवर्धनैः नित्ययुक्तः शुचिर्भूतः प्राप्नोत्यात्मानमात्मना एतदि परमम् ब्रह्मपरम् ब्रह्माधिगच्छति ऋषयश्चैव देवाश्च स्तुवन्त्येतेन तत्पराः स्तूयमानो महादेवः स्तुत्यते नियतात्मभिः भक्तानुकम्पी भगवानात्मसंस्थाकरो विभुः तदैव च मनुष्येषु ये मनुष्याः प्रधानतः आस्तिका श्रद्धधानाश्च बहुभिर्जन्मभिस्तवैः भक्त्या ह्यनन्नमेताना परम् देवम् सनातनम् कर्मणा मनसा वाचा भावेनामिद तेजतः स याना जाग्रमाणश्च प्रजन्मुपविशत्तदा उन्मिषम् निमिषश्चैव चिन्तयन्तः पुनः पुनः शृण्वतः श्रावयन्तश्च कथयन्तश्च ते भवम् स्तुवन्तः स्तूयामानश्च तुष्यन्ति च रमन्ति च जन्मकोटिसहस्रेषु नानासंसारयोनिषु जन्तो विगतपापश्च भवे भक्तिः प्रजायते उत्पन्ना च भवे भक्तिः
ananya sarva bhavatah bhavinah karanam chasya sarva muktasya sarvada yetad deveshu dushprapam manushyeshu nalabhyate nirvidha nirmala rudre bhakti ramya vicharini tasyaiva cha prasadena bhakti rutpadyate nruna yena yanti param siddhim tadbhavagata chetasah ye sarva bhavanugatah prapadyante maheshwaram prapanna vastano devas samsarat tam samudharet eva manye vikunvanti deva samsara mochanam manushyanam rude devam nanya shakti stapo balam iti tenendra kalpena bhagavan sadasatpatih krutivasastutah krishna tandina subhabuddhina stavametam bhagavato brahma svayamadharayat giyate cha sabuddheta brahma shankara sannidhau idam punyam pavitram cha sarvada papanashanam yogadam mokshadam chaiva svargadam toshadam tadha yeva metat pathanti ya yeka bhaktya tu shankare yagati sankhya yoga vrajante tam gatim tadha stavametam prayatnena sada rudrasya sannidhau abjamekam charet bhaktah prapnuya dikshitam phalam yetad rahasyam paramam brahmano hrudi samsthitam brahma provacha shetraya shetrah provacha mrutyave mrutyuh provacha rudrebhyo rudrebhyastam vibhagamat mahatadatasa praptam tandina brahma tadmani tandih provacha supraya gautamaya cha bhargavah vaivasvataya manave gautamah prahamadhava narayanaya sadhaya samadhishthaya dhimate yamaya prah bhagavan sadhyo narayanochutah nachiketaya bhagavan ahavaivasvato yamah markandeyaya vakheya nachiketobhya bhashatah markandeya maya prapto niyamena janardanah tavabhyahamamitrajnastavam dadyankhya visrutam svargamarogyamayushyam dhanyam vedena sammitam nyasavignam vikurvanti danava yaksha rakshasaha pishachalatu dhanava bhuhyaka bhujagapi yah pateta suchih partha brahmachari jitendriyah
अभग्नयोगो वश्यन्तु सो स्वमेध फलं लभेते अभग्नयोगो वश्यन्तु सो स्वमेध फलं लभेते सो स्वमेध फलं लभेते।